गर्भगर्भस्थं एव बीजं विभावसो अनन्तपुण्यफलदं प्रयच्छामि। ॐ प्रकृष्टपापनाशाय प्रकृष्टफलसिद्धे प्रयत्नं करोमीश प्रसीद परमेश्वर। यानि कानि च पापानि जन्मान्तर्गतानि च तानि विनश्यन्तु प्रदक्षिणपदे पदे। पापोऽहं पापकर्माहं पापात्म पापसम्भवं त्रायमा कृपया देव शरणागतवत्सल। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्ष जनार्दन। चलमानं भवति शतायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति दीर्घमायुः। ಸಾಕಿದೋಳು ಅವಾಗ ಮಾಡಿಲ್ಲ ಅವಾಗ ಮಾಡ